नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमंत्री नरेंद्र मोदी प्रावोचत् यत् अद्यतनकार्यान्वितः व्यापक आर्थिक एवं वाणिज्यिक सहयोगः सहैव सामाजिक सुरक्षा सहयोगः भारत ब्रिटेन देशयोः सहभागितायाः कश्चन महत्वपूर्ण क्षणः वर्तते। केन्द्रीय वाणिज्योद्योग मन्त्रिणः पीयूष गोयलस्य सामाजिक सञ्जालीय सन्देशं प्रसारयता प्रधानमन्त्रिणा इमे विचाराः प्रकटीकृताः। प्रधानमन्त्रिणा कथितं यत् इयं CETA प्रणाली भारतस्य कृषकेभ्यः उद्यमिभ्यः सूक्ष्म लघु मध्यम उद्यमेभ्यः च नवीनां गतिं प्रदास्यति, येन नैकानि जीवन्तक्षेत्राणि ब्रिटेन विपण्यां दृढतां प्राप्स्यति। तेन प्रतिपादितं यत् इदं तन्त्रं प्रौद्योगिक्याः व्यावसायिक सेवानां नवोन्मेषणस्य च क्षेत्रे पारस्परिक सहयोगं प्रगाढं विधास्यति। सहैव कुशलानां भारतीय प्रतिभानां गतिशीलतां प्रबलीकरिष्यति। अद्यैव कार्यान्विते अस्य सामाजिक सुरक्षा सहयोगस्य अथवा द्विगुण अंशदान अभिसमयस्य सन्दर्भे प्रधानमन्त्रिणा प्रोक्तं यत् इदं ब्रिटेन देशे अस्थायी रूपेण कार्यरतेभ्यः भारतीय व्यावसायिकेभ्यः अमूल्यं साहाय्यं प्रदास्यति, अथ च भारतीय प्रतिष्ठानानां प्रतिस्पर्धात्मक क्षमतां सुदृढीकरिष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः समाजस्य महते कल्याणाय आयुर्वेदे आधुनिक प्रविधीनां च उपयोगाय आह्वानं कृतवती। ह्यः नवदिल्ल्यां सौश्रुतं 2026 इत्याख्यस्य कार्यक्रमस्य उद्घाटनं समारोहं सम्बोधयन्ती राष्ट्रपतिः न्यगादीत् यत् केन्द्र सर्वकारेण नवीन ऊर्जया सह आयुर्वेद योगौ वैश्विक मञ्चे संस्थापितौ। तया एतदर्थं सन्तोषः प्रकटितः यत् आयुर्वेदिक शल्यक्रियायाः प्राचीन परम्परा वैज्ञानिक मानकानुरूपं दृढीकर्तुं श्लाघनीयाः प्रयासाः विधीयन्ते। केन्द्रीय मन्त्रिमण्डलेन उत्तर प्रदेशस्य 29 राष्ट्रिय राजमार्गात् वाराणसी रिंग रोड इत्येतयोः मध्ये 46 किलोमीटर मितं यावत् व्याप्तं षड्मार्गीय ग्रीनफील्ड एलिवेटेड कॉरिडोर इतीदं हाइब्रिड NUT मॉडल इत्यस्मिन् अनुमोदितम्। ह्यः नवदिल्ल्यां वार्ताहरान् सम्बोधयन् सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् परियोजनायाः आहत्य व्ययः प्रायः 14,500 कोटि रूप्यात्मकः वर्तते, येन नगरीय मार्गजालस्य संकीर्णता न्यूनीभवति तथा च नगरीय गतिशीलतायां वृद्धिः भविष्यति। अस्याः परियोजनायाः प्रभावक्षेत्रे सामान्य यात्राकालः प्रायः 60 निमेषेभ्यः 20 निमेषपर्यन्तं न्यूनी भविष्यति इति अपेक्षते। केन्द्रीय वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन प्रोक्तं यत् समग्र आर्थिक व्यापार सन्धिः व्यापारस्य निवेशस्य नवान्वेषणस्य च नूतनान् मार्गान् उद्घाटयति। आङ्ग्लदैनन्दिने प्रकाशिते एकस्मिन् लेखे श्रीगोयलः अवदत् यत् एषः सन्धिः उद्योगानां कृते अद्वितीय अवसरान् स्रक्षति। सहैव प्रधानमन्त्रिणः नरेन्द्र मोदिनः 47,200 विकसित भारतस्य दूरदृष्टिम् अधिक गतिशीलं करिष्यति। अयं महत्वाकांक्षी सन्धिः भारतस्य जनानां क्षमताम् आकांक्षां च प्रतिबिम्बयन् समाजस्य प्रत्येकं वर्गं सशक्तं करिष्यति इति सः अवोचत्। भारतेन संकेतो दत्तः यत् संयुक्तराष्ट्र सुरक्षा परिषदः परिष्करणे असफलतायाः सहैव वैश्विक संघर्षाणां प्रभावी समाधाने विफलतायाः कारणात् संयुक्तराष्ट्रं प्रति जनानां विश्वासं निरन्तरं न्यूनं भवति। संयुक्तराष्ट्रे बहुपक्षीयतायाः
भविष्योन्मुख सज्जीकरणम् इति विषये आयोजिते मन्त्रिस्तरीय गोलमेज उपवेशने सम्बोधनकाले भारतस्य स्थायी प्रतिनिधिः पी हरीशः अवोचत् यत् सुरक्षा परिषदा प्रचलत्सु संघर्षणेषु सार्थक हस्तक्षेपः नैव विहितः येन अन्ताराष्ट्रिय शान्ति सुरक्षयोः रक्षणाय परिषदः क्षमतायां प्रश्नाः उद्भवन्ति। भारत ऋतु विभागेन ओडिशा राज्ये अत्यधिक वृष्टै रक्तवर्णीय पूर्व संचेतना प्रदत्ता सहैव पृथक् पृथक् स्थानेषु अत्यधिक वृष्टेः संभावना अपि प्रकटिता। पूर्वोत्तर भारतस्य बिहारस्य पश्चिम बंगालस्य उत्तराखण्डस्य च केषुचित् भागेषु अपि प्रचण्ड वृष्टिः अद्य भवितुम् अर्हति। एतदतिरिच्य तमिलनाडु पुदुचेरी कराईकल इत्येतेषु प्रदेशेषु दिने उष्णतरङ्गस्य स्थितिः आशास्ति। ऋतु विभागस्य अनुसारम् अद्य दिल्ली हरियाणा चंडीगढ़ पंजाब रायलसीमा उत्तर प्रदेश इत्येतेषु उष्ण आर्द्र ऋतोः संभावना विद्यते इति वार्ताः। धन्यवादाः। ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಸರ್ವರಿಗೂ ನಮಸ್ಕಾರಗಳು. ಕದಾಚಿತ್ ಕಾಲಿಂದಿ